दशमस्कन्धः अथैकपञ्चाशत्तमोऽध्यायः 51st chapter from sloka 1. श्रीशुक उवाच विलोक्य विनिष्क्रान्तम् उज्जिहानमिवोढुकम् दर्शनीयतमं श्यामं पीतकौचेयवाससम् वक्षसम्भ्राजत्कौस्तुभामुक्तकन्धरम् चतुर्बाहुं नवकञ्जारुणेक्षणम् मुदितं श्रीमते सुकपोलं शुचिस्मितम् विन्दं बिभ्राणं स्फुरन् मकरकुण्डलम् वासुदेवो ह्ययमिति पुमान् श्रीवत्सलाञ्छनः रविन्दाक्षो वनमाल्याति सुन्दरः नारद प्रोक्तैः नान्यो भवितुमर्हति निरायुधः चलन् पद्भ्यां योत्स्येनेन निरायुधः यवनः प्राद्रवन्तं पराङ्मुखम् यावज्जिगृक्षुस्तं दुरापम् अपि योगिना प्राप्तमिवात्मानं हरिणा सपदे पदे दर्शयता दूरं यवनेशोद्रिकन्दरम् पलायनं यदुकुले जातस्य तव नोचितम्
विधिन्ननुगतो नैनं प्रापाहताशुभः पलायनं यदुकुले जातस्य गमनोचितम् नैनं प्रापादाशुभः चित्तोऽपि भगवान् प्राविशद्गिरिकण्डरम् एवं चित्तोऽपि भगवान् प्राविशद्गिरिकन्धरम् एवं चित्तोऽपि भगवान् प्राविशद्गिरिकन्धरम् प्रविष्टः तत्रान्यं शयानं ददृशे नरम् सोऽभिप्रविष्टः तत्रान्यं शयानं ददृशे नरम् सोऽभिप्रविष्टः तत्रान्यं शयानं ददृशे नरम् एवं चित्तोऽपि भगवान् प्राविशद्गिरिकन्धरम् सोऽभिप्रविष्टः तत्रान्यं शयानं ददृशे नरम् मन्दसौ दूरमानीय शिल्पे मामिह साधुवत् नन्वसो दूरमानीय शेते मामिह साधुवत् नन्वसो दूरमानीय शेते मामिह साधुवत् वाचुतं मूढः तं पदा समताडयत् मत्वाच्युतं मूढः पदा समताडयत् इति मत्वाच्युतं मूढः पदा समताडयत् नन्वसो दूरमानीय शेते मामिह साधुवत् इति मत्वाच्युतं मूढः पदा समताडयत् चिरं सुप्तः शनैरुन्मील्य लोचने सवज्राय चिरं सुप्तः शनैरुन्मील्य लोचने सवज्राय चिरं सुप्तः शनैरुन्मील्य लोचने विलोकयन् पार्श्वे तमद्राक्षीडवस्थितम् विलोकयन् पार्श्वे तमद्राक्षीडवस्थितम् विलोकयन् पार्श्वे तमद्राक्षीडवस्थितम् उत्थाय चिरं सुप्तः शनैरुन्मील्य लोचने विलोकयन् पार्श्वे तमद्राक्षीडवस्थितम् तावत्तस्य रुष्टस्य दृष्टिपातेन भारत तावत्तस्य रुष्टस्य दृष्टिपातेन भारत तावत्तस्य रुष्टस्य दृष्टिपातेन भारत तेनाग्निना दग्धो भस्मसाद भवन् क्षणात् तेनाग्निना दग्धो भस्मसाद भवन् क्षणात् तेनाग्निना दग्धो भस्मसाद भवन् क्षणात् तावत्तस्य रुष्टस्य दृष्टिपातेन भारत तेनाग्निना दग्धो भस्मसाद भवन् क्षणात् राजोवाच राजोवाच नाम स पुमान् ब्रह्मन् कस्य किं वीर्य एव च को नाम स पुमान् ब्रह्मन् कस्य किं वीर्य एव च को नाम स पुमान् ब्रह्मन् कस्य किं वीर्य एव च गुहां गतः शिष्ये किं तेजो यवनार्दनः कस्माद्गुहागतशिष्ये किं तेजो यवनार्दनः कस्माद्गुहागतशिष्ये किं तेजो यवनार्दनः राजोवाच को नाम स पुमान् ब्रह्मन् कस्य किं वीर्य एव च कस्माद्गुहागतशिष्ये किं तेजो यवनार्दनः उवाच श्रीशुक उवाच कुकुले जातो मान्धातृतनयो महान् इक्ष्वाकुकुले जातो मान्धातृतनयो महान् स इक्ष्वाकुकुले जातो मान्धातृतनयो महान् मुकुन्द इति ख्यातः ब्रह्मण्यः सत्यसङ्करः मुकुन्द इति ख्यातः ब्रह्मण्यः सत्यसङ्करः मुकुन्द इति ख्यातः ब्रह्मण्यः सत्यसङ्करः श्रीशुक उवाच इक्ष्वाकुकुले जातो मान्धातृतनयो महान् मुकुन्द इति ख्यातः ब्रह्मण्यः सत्यसङ्करः सुरगणैः इन्द्राधीरात्मरक्षणे परित्रस्तैः तद्रक्षां सोऽकरोत् चिरम्
असुरेभ्यः परित्रस्तैः रक्षां स्वकरोच्छिदम् असुरेभ्यः परित्रस्तैः रक्षां स्वकरोच्छिदम् स याचितः सुरगणैः इन्द्राग्निरात्मरक्षणे असुरेभ्यः परित्रस्तैः रक्षां स्वकरोच्छिदम् गुहन्ते स्वपालं मुचुकुन्दमथा ब्रुवन् रज्ज्वागमन्ते स्वपालं मुचुकुन्दमथा ब्रुवन् रज्ज्वागमन्ते स्वपालं मुचुकुन्दमथा ब्रुवन् राजन् विरमतां पृच्छ्नात् भवानः परिपालनात् विरमतां पृच्छ्नात् भवानः परिपालनात् राजन् विरमतां पृच्छ्नात् भवानः परिपालनात् रज्ज्वागमन्ते स्वपालं मुचुकुन्दमथा ब्रुवन् राजन् विरमतां पृच्छ्नात् भवानः परिपालनात् परित्यज्य राज्यं निहतकण्टकम् लोके परित्यज्य राज्यं निहतकण्टकम् लोके परित्यज्य राज्यं निहतकण्टकम् भवान् पालयतो वीर कामास्ते सर्व उज्जिताः अस्मान् पालयतो वीरकामास्ते सर्व उज्जिताः अस्मान् पालयतो वीरकामास्ते सर्व उज्जिताः नरलोके परित्यज्य राज्यं निहतकण्टकम् अस्मान् पालयतो वीरकामास्ते सर्व उज्जिताः महिष्यो भवतो ज्ञातयो मध्यमन्त्रिणः सुधामहिष्यो भवतो ज्ञातयो माध्यमन्त्रिणः सुधामहिष्यो भवतो ज्ञातयो माध्यमन्त्रिणः तुल्यकालीयानाधुना सन्ति कालिताः तुल्यकालीयानाधुना सन्ति कालिताः तुल्यकालीयानाधुना सन्ति कालिताः सुधामहिष्यो भवतो ज्ञातयो माध्यमन्त्रिणः प्रजातुल्यकालीयानाधुना सन्ति कालिताः बलीयान् बलिना भगवान् ईश्वरो व्ययः कालोदयान् बलिनां भगवान् ईश्वरो व्ययः कालोदयान् बलिनां भगवान् ईश्वरो व्ययः पालयते क्रीडन् पशुपालो यथा पशून् प्रजापालयते क्रीडन् पशुपालो यथा पशून् प्रजापालयते क्रीडन् पशुपालो यथा पशून् कालो बलीयान् बलिनां भगवान् ईश्वरो व्ययः प्रजापालयते क्रीडन् पशुपालो यथा पशून् विश्वभद्रं ते ऋते कैवल्यमध्यनः कृष्णेषु भद्रं ते हृदे कैवल्यमध्यनः परमृणेषु भद्रं ते हृदे कैवल्यमध्यनः ईश्वरस्तस्य भगवान् विष्णुरव्ययः एकदेवेश्वरस्तस्य भगवान् विष्णुरव्ययः एकदेवेश्वरस्तस्य भगवान् विष्णुरव्ययः परमृणेषु भद्रं ते हृदे कैवल्यमध्यनः एकदेवेश्वरस्तस्य भगवान् विष्णुरव्ययः तस्य वै देवानभिवन्द्य महायशाः एवमुक्तस्य वै देवानभिवन्द्य महायशाः एवमुक्तस्य वै देवानभिवन्द्य महायशाः गुहाविष्टो निद्रया देवदत्तया अशैष्टगुहाविष्टो निद्रया देवदत्तया अशैष्टगुहाविष्टो निद्रया देवदत्तया एवमुक्तस्य वै देवानभिवन्द्य महायशाः अशैष्टगुहाविष्टो निद्रया देवदत्तया यातं यस्तु मध्ये बोधयेत्त्वामचेतनः स्वामं यस्तु मध्ये बोधयेत्त्वामचेतनः स्वामं यस्तु मध्ये बोधयेत्त्वामचेतनः त्वया दृष्टमात्रस्तु भस्मी भवतु तत्क्षणात् सत्तया दृष्टमात्रस्तु भस्मी भवतु तत्क्षणात् सत्तया दृष्टमात्रस्तु भस्मी भवतु तत्क्षणात् स्वामं यातं यस्तु मध्ये बोधयेत्त्वामचेतनः सत्तया दृष्टमात्रस्तु भस्मी भवतु तत्क्षणात्
यमेन भस्मसानीते भगवान् सात्वतर्षभः भस्मसामीरे भगवान् सात्वतर्षभः यमने भस्मसामीरे भगवान् सात्वतर्षभः आत्मानं दर्शयामास मुचुकुन्दाय धीमते आत्मानं दर्शयामास मुचुकुन्दाय धीमते आत्मानं दर्शयामास मुचुकुन्दाय धीमते यमने भस्मसामीरे भगवान् सात्वतर्षभः आत्मानं दर्शयामास मुचुकुन्दाय धीमते तन्मालोक्य घनश्यामं पीतकौशेयवाससम् आलोक्यघनश्यामं पीतकौशेयवाससं तम् आलोक्यघनश्यामं पीतकौशेयवाससं वक्षसम्भ्राजत् कौस्तुभेन विराजितम् श्रीवत्सवक्षसम्भ्राजत् कौस्तुभेन विराजितं श्रीवत्सवक्षसम्भ्राजत् कौस्तुभेन विराजितं तम् आलोक्यघनश्यामं पीतकौशेयवाससं श्रीवत्सवक्षसम्भ्राजत् कौस्तुभेन विराजितम् चतुर्भुजं रोचमानं वैजयन्त्या च मालया जगं रोचमानं वैजयन्त्या च मालया चतुर्भुजं रोचमानं वैजयन्त्या च मालया प्रसन्नवदनं स्फुरन्मकरकुण्डलम् प्रसन्नवदनं स्फुरन्मकरकुण्डलं चारुप्रसन्नवदनं स्फुरन्मकरकुण्डलं चतुर्भुजं रोचमानं वैजयन्त्या च मालया चारुप्रसन्नवदनं स्फुरन्मकरकुण्डलम् प्रेक्षणीयं नृलोकस्य स अनुरागस्मिते क्षणम् प्रेक्षणीयं प्रलोकस्य अनुरागस्मिते क्षणम् प्रेक्षणीयं प्रलोकस्य अनुरागस्मिते क्षणम् अतीत्य वयसं मत्तमृगेन्द्रोदारविक्रमम् अपेक्ष्य वयसं मत्तमृगेन्द्रोदारविक्रमम् अपेक्ष्य वयसं मत्तमृगेन्द्रोदारविक्रमम् प्रेक्षणीयं प्रलोकस्य अनुरागस्मिते क्षणम् अपेक्ष्य वयसं मत्तमृगेन्द्रोदारविक्रमम् महाबुद्धिः तेजसा तस्य दर्शितः पर्यपृच्छन् महाबुद्धिः तेजसा तस्य दर्शितः पर्यपृच्छन् महाबुद्धिः तेजसा तस्य दर्शितः शनकैराजा दुर्दर्शमिव तेजसा शनकैराजा दुर्दर्शमिव तेजसा शनकैराजा दुर्दर्शमिव तेजसा पर्यपृच्छन् महाबुद्धिः तेजसा तस्य दर्शितः शनकैराजा दुर्दर्शमिव तेजसा नमः श्रीहरये नमः श्रीहरये नमः जीवनस्मरणं